हृदयकमलमध्ये राजितं निर्विकल्पम् सदसदखिलभेदामेकस्वरूपम् प्रकृतिविकृतिशून्यम् नित्यमानन्दरूपम् प्रकृतिविकृतिशून्यम् नित्यमानन्दरूपम् विमलपरमहंसम् रामकृष्णं भजामः विमलपरमहंसं रामकृष्णं भजामः मास्टरः इदानीं त्वमेव सर्वस्य दायित्ववान् अस्य मठस्य सर्वे सोदराः त्वया पुरुषसिंहाः करणीयाः सन्ति नरेन्द्रः परमहंसस्य आदेशानुगुणं वयम् अत्र साधनं कुर्वन्तः स्मः किन्तु रामबाबुः वयं परमहंसस्य दर्शनं कृतवन्तः स्मः अतः अस्माकं कृते साधनस्य आवश्यकता नास्ति इति वदति मास्टरः जनः स्वस्य विश्वासानुगुणं करोतु नरेन्द्रः किन्तु परमहंसः अस्मान् साधनं कर्तुम् उक्तवान् अस्ति इदानीं नरेन्द्रः परमहंसस्य प्रीतिविषये पुनः वदन्नस्ति नरेन्द्रः मम कृते सः भगवतीं कियत् प्रार्थितवान् मम पितुः मरणानन्तरं गृहे खादितुमपि किमपि नासीत् जीवननिर्वहणाय धनमेव नासीत् तदा धनसाहायार्थं भगवतीं प्रार्थितवान् आसीत् मास्टरः तदहं जानामि त्वं पूर्वमेव मां तत् उक्तवान् असि नरेन्द्रः सः माम् अवदत् भगवती उक्तवती अस्ति यत् तव जीवननिर्वहणाय यद्यदावश्यकं तत्सर्वं त्वया साधारणतया लभ्यते इति सः मयि भृशं स्निह्यति स्म तथापि मम हृदये कापि अपवित्रभावना आसीत् चेत् सः मत् कमपि आहारं न स्वीकरोति स्म यदा सः अस्वस्थः आसीत् मम मनः अपि किञ्चित् दुष्टमासीत् तदा कदाचित् तस्मै किमपि खादितुम् अहं दत्तवान् तदा तस्य हस्तः मुखं प्रति किञ्चित् गत्वा अग्रे मुखपर्यन्तं गन्तुम् अशक्त्वा मध्ये तथा एव स्थितवान् तदा सः अवदत् इतोपि त्वं सिद्धः नासि इति कदाचित् मयि

द्वौ अपि किञ्चित् कालं तथा एव उपविष्टौ आस्ताम् पश्चात् मास्तरः अवदत् यूयमेव धन्याः अहर्निशं यूयं परमहंसस्य चिन्तने एव भवथ इति नरेन्द्रः किन्तु भगवत्साक्षात्कारः न लब्धः इति कारणात् अस्मासु प्राणत्यागं कर्तुम् इच्छा तु नागता किल रात्रौ जगन्नाथपुरीतः निरञ्जनः प्रत्यागतवान् तं दृष्ट्वा मठस्य सोदराः सर्वे तुष्टाः अभवन् सः स्वस्य यात्रां वर्णयितुम् आरब्धवान् तस्य वयः उपपञ्चविंशतिवर्षाणि सायन्तनमङ्गलारात्रिकावसानान्तरं केचन सोदराः ध्यानं कुर्वन्तस्सन्ति बहवः तस्मिन् बृहति अजिरे निरञ्जनं परितः उपविश्य संलपन्तः सन्ति नववादनानन्तरं शशिः गुरुमहाराजाय नैवेद्यं कृतवान् अनन्तरं सर्वे रात्रिभोजनं कृतवन्तः